ओंकारोबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं चतुर्थस्कन्ध नवमोऽध्याय। बरप्राप्ति परे ध्रुवंकर गृह को प्रत्यावर्तन। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमं कल्पतरोर्गलितं फलं सुखमुखात् अमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। मैत्रेय उवाच तो एवम् उत्सन्नभयावरुक्रमे कृतावनामा प्रददुस्त्रिविष्टपं सहस्रशीर्षापि ततो गरुत्मता मधुरवनं भृत्य दिदृक्षया गतः। स वै धिया जोगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं त्वरितप्रभं तिरोहितं स शुभोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। तद्दर्शनेनागतसाध्वसक्किता बवन्दताङ्गं विनमय दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निभार्भक शुम्भन्निपास्येन भुजिरैवाश्लिषन्। सतं विवक्षतं मतद्बिन्दं हरिर्ज्ञात्वा सर्वस्य च हृदयवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना स्पर्शबालं कृपया कपोले। स वै तदैव प्रतिपादितां गिरं दैवीं परिज्ञातपरात्मनिर्णय तं भक्तिभावोऽभ्यगृणादसत्वरं परिश्रुतो श्रवसं ध्रुवकितिः। ध्रुव उवाच
योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधर स्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। एकस्त्वमेव भगवन् अनिदमात्मशक्त्या मायाख्यगेरुगुणया महदाद्यशेषं सृष्ट्वानुवेश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु वसुवद्विभासि त्वदत्तया वयुनये अदमचेष्टविश्वं सुप्तप्रबुद्धैव नाथ भवत्प्रपन्न तस्यापवर्ग्यशरणं तव पादमूलं विस्मर्यते कृतविदा कथमर्थबन्धो नूनं विमृष्टमतयस्तव माययाते ये त्वां भवाप्ययो विमोक्षणमन्यहेतु अर्चन्ति कल्पकतरुं कुणपोपभोग्य इच्छन्ति यत्स्पर्शजं निरयेऽपि नृणाम् जानिर्वृतिस्तनभृतां तव पादपद्म ध्यानात् भवज्जन कथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वम् अहि मन्यपि नाथमाभूत् किं त्वत्काशीतृळितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयात् अनन्तमहताम् अमूलाशयानां जैनाञ्जसो लवणो मुरुव्यसनं भवाब्धिं देशे भवद्गुणकथामृतपानवत्तः तेन स्वरन्त्यतितरां प्रियमीशमर्त्यं जे चान्वदः श्रुतसुहृद्गृहभित्तदारा जे त्वच्च नाभ भवदीयपदारविन्द सौगन्ध्यलब्धहृदयेषु कृतप्रसङ्गा तिर्यं नगद्विज सरीसृपदेवदैत्य मर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्तविष्टमजते महदाद्युनेकं नातः परं परमविद्मि न यत्र बालः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् सदृगन् अनन्तसखसन्तदुदङ्के जन्नाभिसिन्धुरुहकाञ्जनलोकपद्मं गर्भे द्युमान् भगवते प्रणतस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांश्च यद्बुद्ध्यविस्थित खण्डितं सुदृष्ट्या द्रष्टा स्थितावधिमुखो व्यतिरिक्त आप्से यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तयो अनुपूर्व्या तद्ब्रह्म विश्वभवतम् एकम् अनन्तमाद्यम् आनन्दमात्रम् अविकारम् अहं प्रपद्ये सत्याशीषो हि भगवन् तव पादपद्म आशीस्तथानुभजतः पुरुषार्थमूर्ते अप्येवमर्य भगवान् परिपाति दीनान् वास्यैव वत्सकमनु ग्रहकातुरस्मान् मैत्रेयोवाच अथाभिष्टुत एवं वै तत्सङ्कल्पेन धीमता भृत्यानुरक्त भगवान् प्रतिनन्देदमं ब्रवीत् श्रीभगवानुवाच वेदाहं ते व्यवसितं हृदि राजन्यबालक तत्प्रदच्छामि भद्रं ते दुरापमोमि सुव्रत नान्यैरधिष्ठितं भद्र जद्भ्राजिष्णु ध्रुवकिति यत्र ग्रहर्क्षताराणां ज्योतिषां चक्रमायुधम् मेढ्यां गोचक्रवत्स्थास्नु परस्तात् कल्पवासिनां धर्मोऽग्ने कश्यपः शुक्रो मुनयो ये वनौकसः चरन्ति दक्षिणे कृत्य भ्रमन्तो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंशय
षट्त्रिंशत्वर्षसाहस्रं रक्षिता व्याहतेन्द्रिय त्वद्भ्रातार्जुत्तमे नष्टे मृगयायां तु तन्मनः अन्वेषन्ति वनं माता दावाग्निं सा प्रवेक्ष्यति इष्टा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मां संस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशेभ्यस्तं यतो न वर्तते गतः मैत्रेय उवाच इत्यर्चितः स भगवान् अतिदिश्यात्मनः पदं बालस्य पश्यतो धाम स्वमगाद् गरुडध्वजः सोऽपि सङ्कल्पजं विष्णुः पादसेवोपसादितं प्राप्य सङ्कल्पनिर्वाणं नातिप्रीत्यो विगात्पुरम् विदुर उवाच सुदुर्लभं यत् परमं पदं हरे मायाविनश्वचरणार्चनार्जितं लब्ध्वाप्यसिद्ध्यर्थम् अविवेकजन्मना कथं सुमात्मानम् ममन्यतार्थवेत् मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैर्हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्कृत्तापमुवेवान् ध्रुव उवाच समाधीनानैकभवेन यत्पदं विदुः सनन्दादयोर्ज्वरे तत मासैरहं षड्भिरमुष्य पादयो छायामुपेत्य अपगतः कृतं मतिः अहो बत ममानात्म्यं मन्दभाग्यस्य पश्यत भवच्छीदः पादमूलं गत्वा जाते जदन्तवत् मतिर्विदुषिता देवैः पतद्भिरसहिष्णुभिः जो नारदवचस्तथ्यं नाग्राही समसत्तमः दैवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक् तप्ये द्वितीये पश्यति भ्रातृव्यहृद्रुजा मयैतत्प्रार्थितं व्यर्थं चिकित्सेव गतायुषी प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्छीदम् अजाचेऽहं भवं भाग्यं विवर्जितः स्वाराज्यं यच्छतु मूढ्यान् मानो मे विकिता बत ईश्वरात् क्षीणपुण्येन फलिकारानिवारणः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजस्तात् भवादृशा जना वाञ्छन्ति तद्यास्मृतेर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायन्तां सम्परित्य यथागतं राजा न श्रद्धते भद्रम् अभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षे हर्षवेगेन दर्शितः वार्ता हर्तृरतिप्रीतो हारं प्रादान्महाधनम् सप्तश्वं रथमारोह्य कार्तस्वरपरिष्कृतं ब्राह्मणैः कुलवृद्धैश्च पर्याप्तो मत्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्राम पुरातूर्णम् आत्मजाभिक्षणोत्सुक सुनीति सुरुचि स्वस्य महिष्यो रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजक्रतुः तं दृष्टोपवनाभ्यासम् आयान्तं तरसा रथात् अवरुह्य नृपस्तूर्ण्यम् आसाद्य प्रेमविह्वल परिरेभिङ्गजं दुर्भ्यां दीर्घोत्कण्ठमनाह्वसन् विश्वक्सेनाग्रिं संस्पर्श हताशेषागवन्दनम् अथ जिघ्रन्मुहुर्मूर्ध्नि
शीतैर्नयनबारिभिः स्नापयामास तनयं जातुर्धाम मनोरथः अभिवन्द्य पितुः पादा वासिर्भिश्चाभिमन्त्रित ननाम मातरौ शीर्णा सत्कृत सज्जनाग्रण्यः सुरुचिस्तं समुत्थाप्य पादावनतं बर्भकं परिष्वज्याह जीवेति बाष्पगद्गदया गिराम् जस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरि तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम् उत्तमश्च ध्रुवशोभा वन्योन्यं प्रेम वैहुळौ अङ्गसङ्गादुत्पल कावसौघ्रं मुहुरुहत सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं सुतम् उपगुह्य जहाव्याधिं तदङ्गस्पर्शनिर्वृता पयस्तनाभ्यां शुस्राव नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीर वीर शिवो मुहुः तां ससंसृजानराज्ञीं दृष्ट्या ते पुत्रार्त्या प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलं भुवः अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा जदन्यो ध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम् लाल्यमानं जनैरेवं ध्रुवं सभ्रातरं नृपः आरोप्य करणीं दृष्ट स्तूयमानो अभिषत्पुरम् तत्र तत्रोपोसंक्लुप्तैर्लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः उगपोतैस्तत्विधौ च्युतपल्लववासस्र मुक्तादाम विलम्बिभिः उपस्कृतं प्रतिद्वारम् अपां कुम्भैः सदीपकैः प्राकारैर्गोपुरागारैः सातकुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमद्विमानशिखरद्युभिः मुष्टचत्वरक्षमार्गं चन्दनचर्चितं लाजाक्षतैः पुष्पफलैस्तण्डुलैर्वळैर्विर्जुतं ध्रुवाय पथदृष्टाय तत्र तत्र पुरस्त्य सिद्धार्थ्याख्यत दद्युम्बु दुर्वापुष्पफलानि च उपजघ्नु प्रयुञ्जाना वात्सल्यादाशिषः सति शृणुस्त्वद्बल्गुगुहितानि प्राविशत् भवनं पितुः महामणिभ्रातमये स तस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसत् दिविदेववत् पयः तेन निभा सज्जा दान्तो रुक्मपरिच्छदा आसनानि महाराणि यत्र रुक्मा उपस्कारा यत्र स्फटिककुब्जेषु महामारकतेषु च मणिप्रदीपाः भान्ति ललनारत्नसंयुताः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कुजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः वाप्यो वैदुर्यसोपान पद्मोत्पलकुमुद्भति हंसकारुण्डवकुलैर्जुष्टाचक्राहसारसैः उत्तानपादराजर्षि प्रभावं तनयस्य तं श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परम् विख्योडभयसन्तं प्रकृतीनां च सम्मतम् अनुरक्तप्रदं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च प्रवयस माकळज्य विशाम्पति वनं विरक्तः प्रातिष्ठत् बिम्रसन्नात्मनो गतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम नवमोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं
यदि शुद्धं वशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।